महर्षीणां भृगुरहं गिरामस्म्येकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः महर्षीणां भृगुरहं महर्षीणाम् मूर्धन्य श षरदीर्घणा दीर्घ महर्षीणां भृगुरहं भृगुरहं गिरामस्म्ये कमक्षरं गिरामस्म्ये गिरामस्म्ये मनन्तर अर्धस अर्ध म पूर्ति ये संयुक्ताक्षर गिरामस्म्येकमक्षरं मक्षरं मम मेले आघात गिरामस्म्येकमक्षरं यज्ञानां जपयज्ञोऽस्मि यज्ञा यो मेले आघात यज्ञ अथवा यज्जियानां जपयज्जोस्मि स्थावराणां हिमालयः स्थावराणां स्थाव स्था स अधिक था था महाप्राण दीर्घ स्थावराणां हिमालयः नोडोणा पूर्ति श्लोक महर्षीणां भृगुरहङ्गिरामस्म्येकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथस् सिद्धानां कपिलो मुनिः अश्वत्थस् सर्ववृक्षाणान् अश्वत्थस् शब्द आघात मेले गमन अश्वत्थस् सर्ववृक्षाणान् देवर्षीणा च नारदः देवर्षीणा मूर्धन्यश एकार दीर्घ मेणा दीर्घि नन्तर अनुस्वारद उच्चारणे तगु देवर्षीणाञ्चनारदः गन्धर्वाणाञ्चित्ररथस् चित्र चिमेले आघात मुन्दे रथ थ महाप्राण रस्व गन्धर्वाणां चित्ररथस् सिद्धानां कपिलो मुनिः सिद्धानां सिमेले आघतः सिद्धानां कपिलो मुनिः विसर्गदोच्चारणैः मुनिः नोडोण पूर्तिश्लोक मोम् अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः विद्धि मामृतोद्भवम् ऐरावतङ्गजेन्द्राणान् नराणाञ्च नराधिपम् उच्चैःश्रव समश्वाना उच्चैः श्रव, श्रव आगत मश्वाना अनुस्वारद उच्चारणे नासिकाव रीति उच्चैश्रवसमश्वाना विद्धि माम मृतोद्भवं विदि इल विद्धि धि महाप्राण रस्व विद्धि महा मामृतोभवम् ഐരാവ ഐരാവതം അനുസ്വാര ഉച്ചാരണ കവർഗത അനുനാസിക്ക ഐരാവത ഗജേന്ദ്രാണ ഇല്ല ഗജേന്ദ്രാ നരാണിപം ನರಾಧಿಪಂ ಕೊನೆಯ ಚರಣ ತುಂಬಾ ಸರಳವಾಗಿದೆ ಎಲ್ಲಿಯೂ ಆಘಾತಗಳು ಇಲ್ಲ ರಸ್ವ ರಸ್ವದೀರ್ಘದ ಮೇಲೆ ಗಮನ ಕೊಡಬೇಕು ನೋಡೋಣ ಪೂರ್ತಿ ಶ್ಲೋಕ ಮೂಲಗೀತೆಯ ಪ್ರಕಾರ ಉಚ್ಚೈಶ್ರವ ವಿದ್ಧಿ ಮಾಮೃತೋದ್ಭವಂ ऐरावतङ्गजेन्द्राणान्नराणां च नराधिपम्